समन्ता चक्रवालेषु अत्रा गच्छन्तु देवता सद्धम्मं मुनिराजस्य सुनन्तु सग्गमुक्तदं परित्तश्रवणकालो अयं बदन्ता परित्तश्रवणकालो अयं बदन्ता परित्तधम्मश्रवणकालो अयं बदन्ता नमो तस्से भगवतो अरहतो सम्मा सम्बुද්දස්ස नमो तस्से भगवतो अरहतो सम्मा सम्बुද්දස්ස नमो तस्से भगवतो अरहतो सम्मा सम्बुද්දස්ස एवं मे सुतन्ने कं समयं भगवा सावत्तियं विहरति जेतवने अनाथपिण्डिकस्य आरामे अतको अन्यतरा देवता अभिकान्ताय रत्या अभिकान्तवन्ना केवलकप्पं जेतवनन्नो भासित्वा येन भगवतेनुपसङ्कमित्वा भगवन्तं अभिवादित्वा एकमन्तं नट्टासि एकमन्तं तिताकोसा देवता भगवन्तं गाताय अजभासि बहो देवा मनुष्या च मङ्गलानि अचिन्तयन् आकाङ्क्षमाणासोत्थानं ब्रूहि मङ्गलमुत्तमम् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानान्नेतं मङ्गलमुत्तमं पतिरूपदेशवासो च पुब्बे च कथपुण्यता आत्मसम्मापनिधि च एतं मङ्गलमुत्तमं बाहुसत्यं च सिप्पं च विनयो च सुशिक्षितो सुभाषिता च आवाचा एतं मङ्गलमुत्तमं माता पितुपाट्टानं पुत्रदारस्य सङ्गो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं दानं च धम्मचर्या च ज्ञातकानां च सङ्गो अनवज्यानि कर्माणि एतं मङ्गलमुत्तमं आरतिविरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं गारवो च निवातो च सन्तुष्टि च कथञ्युता कालेन धम्मश्रवणं एतं मङ्गलमुत्तमं कान्ति च शोभचास्यता समनानां च दर्शनं कालेन धम्मसाकच्छा एतं मङ्गलमुत्तमं तपो च ब्रह्मचर्यं च आर्यसत्यान् दर्शनं निब्बानसत्यक्रिया च एतं मङ्गलमुत्तमं पुट्टस्य लोकधम्मे चित्तं यस्य न कम्पते अशोकं विरजं केमन्येतं मङ्गलमुत्तमं एतादृशानि कृत्वान् सब्बत्तमपराजिता सब्बत्तसोत्तिं गच्छन्ति तं तेषां मङ्गलमुत्तमन्ति एतेन सत्यवाज्येन दुःखावोपशमिन्तु ते एतेन सत्यवाज्येन भयावोपशमिन्तु ते एतेन सत्यवाज्येन रोगावोपशमिन्तु ते एतेन सत्येन सुवात्ति होतु नाकात्ययाक्भूतानां पापज्ञानिवारणा परित्तसानुभावेन हन्तु ते सन्नुपद्यवे नाकात्ययाक्भूतानां पापज्ञानिवारणा परित्तसानुभावेन हन्तु ते सन्नुपद्यवे नाकात्ययाक्भूतानां पापज्ञानिवारणा परित्तसानुभावेन हन्तु ते सन्नुपद्यवे जयो मुनिन्दस्य सुबोधिमूले अहोसिमारस्य पराजयो हि उग्रसेयुं देवगणापसन्ना एतेन सत्येन जयसु मह्यं
ජයෝ මුනින්දස්ස සුබෝධිමූලේ අහෝසිමාරස්ස පරාජයෝහි උග්ගෝසයුන් දේවගනාපසන්නා ඒතේන සච්චේන ජයසු මහියන් ජයෝ මුනින්දස්ස සුබෝධිමූලේ අහෝසිමාරස්ස පරාජයෝහි උග්ගෝසයුන් දේවගනාපසන්නා ඒතේන සච්චේන ජයසු මහියන් සාදු සාදු සාදු